Hello, hi to everyone. I welcome you all to my channel Mantro. Today I am here with the powerful Ganesha Dashakshara mantra. It has 10 slokas. It is good to chant in early morning times to get good result to fulfill your desires in your life. Let's start. दशाक्षर मंत्रस्तोत्रम श्री गणेशाय नमः। मुद्गल उवाच असच्छक्तिश्च सत्सूर्य समो विष्णुर्महामुने अव्यक्तशङ्करस्तेषां संयोगे गणपो भवेत्। संयोगे मायया युक्तो गणेशो ब्रह्मनायकः अयोगे मायया हीनो भवति मुनिसत्तमा। संयोगा योगयोगे योगो गणेशसंज्ञितः शान्तिभ्यः शान्तिदः प्रोक्तो भजने भक्तिसंयुतः। एवमुक्त्वा गणेशस्य ददौ मन्त्रं समुद्गलः एकाक्षरं विधियुतं ततस्सोऽन्तर्हितोऽभवत्। ततोऽहं गणराजन् तमभजं सर्वभावतः तेन शान्तिसमायुक्तश्चरामि त्वक्कुतो भयः। न गणेशात् परं ब्रह्म न गणेशात् परं तपः न गणेशात् परं कर्म ज्ञानं न गणपात् परं न गणेशात् परो योगो भक्तिर्न गणपात् परा। तस्मात् स सर्वपूज्योऽयं सर्वादौ सिद्धिदायकः। गणेशानं परित्यज्य कर्मज्ञानादिकं चरेत् तत्सर्वं निष्फलं याति भस्म प्रहुतं यथा। सर्वंस्त्यज्य गणेशं यो भजते नन्यचेतसा सर्वसिद्धिर्लभेत् सद्यो ब्रह्मभूतः कथ्यते। एवमुक्त्वा त्रितस्तस्मै ददौ मन्त्रं दशाक्षरं विधियुक्तं ततस्साक्षादन्तर्धाने चकारः। इति दशाक्षर मंत्रस्तोत्रं समाप्तम्। If you have liked this video, please do subscribe and turn on the notification.